12 ज्योतिर्लिंगों के नाम और शिव मंत्र सुने एक साथ इस भजन में। श्री शिवाय नमस्तुभ्यं, श्री शिवाय नमस्तुभ्यं। शिव का तुम ध्यान धरो, शिव लीलामृत पठन करो। श्री शिवाय नमस्तुभ्यं, श्री शिवाय नमस्तुभ्यं। भोले शिव का प्यारा रूप, कपूर जलाओ जलाओ धूप। नमः नमः ज्योतिर्लिंगम, श्री शिवाय नमस्तुभ्यं। सोमनाथं नागेश्वरं, श्री शिवाय नमस्तुभ्यं। भीमाशंकर त्र्यंबकेश्वरं, श्री शिवाय नमस्तुभ्यं। वैद्यनाथं कृष्णेश्वरं, श्री शिवाय नमस्तुभ्यं। महाकालेश्वर विश्वनाथं, श्री शिवाय नमस्तुभ्यं। ओंकारेश्वरं रामेश्वरं, श्री शिवाय नमस्तुभ्यं। केदारनाथं मल्लिकार्जुनं, श्री शिवाय नमस्तुभ्यं। श्री शिवाय नमस्तुभ्यं, श्री शिवाय नमस्तुभ्यं। शिव का तुम ध्यान धरो, शिव लीलामृत पठन करो। श्री शिवाय नमस्तुभ्यं, श्री शिवाय नमस्तुभ्यं। नमः नमः ज्योतिर्लिंगम, श्री शिवाय नमस्तुभ्यं। श्री शिवाय नमस्तुभ्यं, श्री शिवाय नमस्तुभ्यं। स्तोत्र, मंत्र, संपूर्ण भगवद्गीता, भजन, भक्तिगीतं, हास्य कविता, डोहाळे, पाळणे आणि खास उखाणे व महिलांसाठी उपयुक्त अशा किचन टिप्स हे सर्व काही पाहण्यासाठी माझ्या यूट्यूब चॅनलला आपण अजून सबस्क्राईब केले नसेल तर एकदा नक्की सबस्क्राईब करा आणि लाईक व शेअर करायला विसरू नका।